ऋषिः दधीचिः। भाद्रपद मासस्य अष्टम्यां तिथौ बिहार प्रदेशस्य सीतापुर नगरे जातः अयम् प्राचीनस्य भारतस्य वैदिकः ऋषिः आसीत्। तस्य मातुः नाम चित्ती तथा च पितुः नाम अथर्वा आस्ताम्। प्राचीन कथानुसारं सः विश्वे ब्रह्मविद्यायाः ज्ञानी आसीत्। तदा ब्रह्मविद्यायाः ज्ञानं केवलं तस्य समीपे एव आसीत्। इन्द्रः अपि ब्रह्मविद्यायाः ज्ञानं प्राप्तुम् इच्छति स्म, किन्तु ऋषिः दधीचिः केवलम् अश्वनीकुमाराय एव ब्रह्मविद्यायाः ज्ञानं दत्तवान्। दधीचि ऋषेः जीवनं लोककल्याणार्थम् एव आसीत्। सः अत्यधिकः विनम्रः आसीत्। यदा सः ज्ञातवान् यत् विश्वे दानवानां वधः केवलम् अस्थिभिः निर्मितेन शस्त्रेण एव भविष्यति, तदा दधीचिः विना विलम्बेन इन्द्राय अस्थिदानं कृतवान्। तस्य मृत्योः समये तस्य भार्या गभस्तिनी गर्भवती आसीत्। सा सती भवितुम् इच्छति स्म, किन्तु तस्याः गर्भे पुत्रः आसीत्। अतः सर्वे देवाः तस्यै सती न भवितुं परामर्शं दत्तवन्तः। तदा गभस्तिनी तस्याः गर्भं पीपलवृक्षाय दत्त्वा सती अभवत्। अनन्तरं तस्याः पुत्रः पिप्पलादः प्रसिद्धः अभवत्।